प्रपरश्वः? प्रपरश्वः बलिप्रतिपदा तिथिः अस्ति। तस्मिन् दिने विष्णुः वामनरूपेण आगत्य असुरनृपं महाबलिं दानं पृष्टवान्। किं दानं पृष्टवान्? एकदा बलिचक्रवर्तिः अश्वमेधयागं कृतवान्। तदा आगतेभ्यः ब्राह्मणेभ्यः दानादिकं कुर्वन् आसीत्। तस्मिन् समये विष्णुः वटुरूपेण तत्र गत्वा त्रिपादपरिमितं स्थलं ददातु इति पृष्टवान्। बलिः दातुं सिद्धः अभवत्। बलिः भूमिं दर्शितवान्। तदा वामनरूपी विष्णु उन्नतः भूत्वा प्रथमपादं सम्पूर्णभूमेः उपरि एव स्थापितवान्। द्वितीयपादम् आकाशे स्थापितवान्। तृतीय कुत्र इति पृष्टवान्। तदा बलिचक्रवर्तिः मम शिरसि एव स्थापयतु इति विनम्रतया उपविष्टवान्। तदा देवः तस्य शिरसि पादं स्थापयित्वा तं पाताललोकं प्रापितवान्। ओ, अतः बलिप्रतिपदा आचरामः। सर्वत्र दीपं किमर्थं ज्वालयामः? पुरा रामः रावणहननं कृत्वा वनवासं समापयित्वा अयोध्यां प्रत्यागतवान्। अतः सम्पूर्ण अयोध्यां दीपैः अलङ्कृतवन्तः। अतः वयमपि दीपं ज्वालयित्वा अन्धकारस्य अधर्मस्य च नाशं कुर्मः। अस्तु, तर्हि अहं शीघ्रं निद्रां करोमि। श्वः मधुरं खादित्वा स्फोटकं ज्वालयिष्यामि। दीपावलिपर्वणः शुभाशयाः।